नमः। ओम दिगंबर नमः। ओम अस्त्रमूर्ते नमः। ओम अनेकाय नमः। ओम पशुपते नमः। ओम देवा नमः। ओम महादेव नमः। ओम हरे नमः। ओम पूजदेव नमः। ओम व्यग्र नमः। ओम दक्षपाद नमः। ओम हरा नमः। ओम भगवते नमः। ओम व्यक्त नमः। ओम सहस्राक्ष नमः। ओम सहस्रपाद नमः। ओम भगव नमः। ओम अनंत नमः। ओम तारक नमः। ओम परमेश्वराय नमः। पदे नमः। ओम नृपान्तिका नमः। ओम ऊर्ध्वा नमः। ओम ऊर्ध्वलिंग नमः। ओम हिरण्य नमः। ओम हिरण्यलिंग नमः। ओम सुवर्ण नमः। ओम सुवर्णलिंग नमः। ओम दिव्य नमः। ओम दिवलिंग नमः। ओम भव नमः। ओम भवलिंग नमः। ओम शर्व नमः। ओम शर्वलिंगाय नमः। ओम शिव नमः। ओम शिवलिंग नमः। ओम ज्वल नमः। ओम ज्वलिंग नमः। ओम आत्मा नमः। ओम आत्मलिंग नमः। ओम परमा नमः। ओम परमलिंगाय नमः। मात्रां तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिह ब्रह्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टां दारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणस्यतां त्वां वृणे। आरुज्यवन्ने तपसोऽधिजा वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य పెట్టుకో. ఆ పూలు నేను తీసిన పైన గులాబ్ మల్లె పూలు తీసి ఆ గులాబ్ పూలు పెట్టండి. ఇలా కొన్ని నేను పప్పులు పెట్టిన తర్వాత కొన్ని ఆవలు మొత్తం పెట్టాను. కీర్తిశ్చవరిణా సహ ప్రాదుర్భవతాస్మి రాష్ట్రేऽస్మిन् కీర్తివర్ధనాజ్మే శుద్ధివాసామలాం జ్యేష్ఠాం లక్ష్మీర్నాశయామ్యః అభోదమసమభ్యం చ సర్వాణి గృహాత్ గంధద్వారాం దురాధుషాం నిత్యపుష్టాం కరీషిణీం వేసి పెట్టండి. తామిహ లక్ష్మయే శ్రియం శ్రీర్మే భజతు अलक्ष्मीर्मे नश्यतु मनसः काममागोदुं वाचः सत्यमशीमहि पशूनागो रूपमन्धिर्मये लक्ष्मीं जातवेदो ममामः स्ताममामः जातवेदो लक्ष्मीमणपगामिनीं चिह्नेतैति विश्रुताः हसयः पुत्राः श्रीरेव धनं मे दृतां देवी।